शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तु नुवन्ति दिव्यैस्तवैर् वेदै सांगपदक्रमोपनिषदैर्गायन्ति यमसामगाः ध्यानावस्थितपदगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुरासुरगणा देवाय तस्मै नमः अद श्रीमद्भगवद्गीता माहात्म्यम् श्री परमात्मने नमः गीता शास्त्रमिदं पुण्यम् य पठेत् यतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसाम् जलस्नानं दिने दिने सकृत गीताम्बसे स्नानं संसारमलनाशनं गीता स्वगीता कर्तव्या किमन्यै शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिस्त्रिता भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिस्त्रितम् गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपाल नन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतं एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा अथ अर्जुन विषाद योग नामको प्रथमोऽध्यायः आरभ्यते धृतराष्ट्र उवाच कर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयोत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुख सङ्गम्य राजा वचनमब्रवीत् पश्येताम् पाण्डवपुत्राणाम् आचार्य अतीमम् व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शौरा महिष्वाता भीमार्जुन समायुधे योयोधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतश्चेकितान काशीराजश्च विद्यमान पुरोजित कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च विद्यमान सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् प्रवेमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तस्तथैव च अन्ये च बहवः शौरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्जयन् हर्षन् पुरवृद्धः पितामह सिंहनादं विनयोज्ये शङ्खं दद्मो प्रतापवान् ततः शङ्खश्च धैर्यश्च पणवानकगोमुखाः
सहसैवाभ्यहन्यन्त सशब्दस्तुमलो भवत् तथा श्वेतैर्हगैर्युक्ते महति सिन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदधमतुः पञ्चजन्यम् ऋषिकेशौ देवदत्तम् धनञ्जयः पौण्डम् दद्मौ महाशङ्खम् भीमकर्मा वृकोदरः अनन्तविजयम् राजा कुन्तै पुत्रो युधिष्ठिरः नकुला सह देवश्च सुघोषमणिपुष्पकौ कस्यश्च परमेश्वासः शिखण्डे च महारथः दृष्टतुन्योऽपि राटश्च सत्यकेश्च पराजितः द्रुपदौ द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधात्र राष्ट्राणाम् हृदयानि व्यतारयत् नवश्च पृथिवीम् चैव तुमलोऽप्यनुनादयन् अथाप्यवस्थितान् दृष्ट्वा धाट्टराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशम् तथा वाक्यम् इदमाहमहिपते अर्जुन उवाच सेनयोर्वयोर्मध्ये रथम् स्थापयमेच्युता यावदेतान् निरीक्षेऽहम् योद्धु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे युध्यमानान् वीक्षेऽहम् य एतेऽत्र समागताः धाटराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सैनयोर्वयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरोन्निति तत्ता पश्य स्थितान् पार्थः पितृनः पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखेस्तथा श्वशुरान् सुहृदश्चैव सेनयोर्वयोरपि तान् समीक्ष्य स कौन्तेय्यः सर्वान् बन्धोऽनवस्थितान् कृपया परया विष्टो विशेषन्निदमब्रवीत् अर्जुन उवाच दृष्टे मम स्वजनम् कृष्ण युयुक्तुम् समुपस्थितम् सेतन्ति मम गात्राणि मुखम् च परिशुष्यते वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवम् संसते हस्तात् त्वच्चैव परितह्यते न च शक्नोम्यवस्थातुम् भ्रमतैव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनु पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयम् कृष्ण न च राज्यम् सुखानि च किम् नो राज्येन गोविन्द किम् भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितम् नो राज्यम् भोगः सुखानि च त इमे वस्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रा तथैव च पितामहाः मातुलाः श्वशुरा पौत्राः शालाः सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतुम् किम् नु महि कृते निहत्य धाटराष्ट्रान्नः का प्रीतेस्य जनार्दन पापमेवाश्रये तस्मान् हत्वेतानात्तकायिनः तस्मान्नार्हापयम् हन्तुम् धाटराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः स्याम माधवः यद्यपि तेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतम् दोषम् मित्रद्रोहे च पातकम् कथम् न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतम् दोषम् प्रपश्यद्भिर्जनार्दन
कुलक्षणे प्रणश्यन्ते कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णा मधर्मा विभवत्युता अधर्मा विभवत् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुपास्नेया जायते वर्णसंकरः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डो जगत्क्रिया दोषैरैतैकुलघ्नानां वर्णसंकरकारकैः उत्साप्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धाटराष्ट्रारणे हन्युः तन्मे क्षेमकरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुन सङ्ख्यैरथोपस्थ उपापिशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद् भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ ॐ सांख्ययोगन्नामको अथ द्वितीयोऽध्यायः सञ्जय उवाच तं तथा कृपया विष्टम् अश्रुपूर्णकुलेक्षणम् विषेदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनाद्यजुष्टम स्वर्ग्यम् अकीर्तिकरमर्जुन क्लेप्यम् मास्मगम पार्थ नैतद्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथम् भीष्ममहम् सङ्ख्ये द्रोणम् च मधुसूदन इषु मे प्रतियोद्यामे पूजार्ह परिशोदन गुरुन् हत्वा हि महानुभावा श्रेयो भोक्तुम् भेक्षमपेह लोके हत्वार्थकामास्तु गुरुन्निहैव भुञ्जीय भोगान् रुधिरा प्रदिग्धान् न चेत् विद्वात्करन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जीव श्यामा सेवन्विता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वाम् धर्म सम्मूढचेताः यच्छ्रेयः स्यात् निश्चितम् ब्रूहि तन्मे शिष्यस्नेहम् शाति माम् त्वाम् प्रपन्नम् न हि प्रपश्यामि ममापनुद्या यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसन्पत्नमृद्धम् राज्यम् सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशम् गुणाकेशापरन्तप न योज्य इति गोविन्दम् उक्त्वा तुष्टिम् बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषेदन्तमिदम् वचः श्रीभगवानुवाच अशोच्यान्वशोचस्वम् प्रज्ञावादास्य भाषते गतासो न गतासोश्च नानुशोचन्ति पण्डिताः न त्वेवाहम् जातु नासम् न त्वम् नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारम् यौवनम् जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यते मा
मात्रस्पर्शस्तु कौन्तेय्या शीतोष्णः सुख दुःखदाः आगमा पायिनो नित्या तात दीक्षस्व भारता यम हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःख सुखं धीरं सोमृतत्वाय कल्पते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः तुल्योस्तत्त्वदर्शिभिः अविनाशित तद्विद्धे येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तमन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युद्यस्य भारत य एनम् विद्विहन्तारम् यश्चेनम् मन्यते हतम् उभातौ न विजानीतौ नायम् हन्ति न हन्यते न जायते प्रियते वा कदाचित् नायम् भूत्वा भविता वा न भूयात् अजो नित्या शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनम् नित्यम् य एनमजमव्ययम् कथम् सा पुरुषा पार्थ कम घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा न्यन्यानि संयाति नवानि देहि नैनम् छिन्दन्ति शस्त्राणि नैनम् दहति पापका न चैनम् क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदायोऽयम् अग्लेद्योऽशोष्य एव च नित्या सर्वगतस्थाणो अचलोऽयम् सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवम् विधिद्वैनम् नानुशोचितुमर्हति अथ चैनम् नित्यजातम् नित्यम् वा मन्यते मृतम् तथापि त्वम् महाबाहो नैवम् शोचितुमर्हति जातस्य हि ध्रुवो मृत्युः ध्रुवम् जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वम् शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचार्यवत् पश्यति कश्चिदेन माश्चर्यवत् वदतिर्थैव चान्या आश्चर्यवच्चेन मन्या शृणोति सुत्वापीनम् वेद न चैव कश्चित् देहे नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वम् शोचितुमर्हसि स्वधर्ममपि चावीक्ष्य न पितुमर्हसि धर्म्याप्येयम् धार्क्षेयो यच्छत्रियस्य न विद्यते यत्रेच्छया चोपपन्नम् स्वर्गद्वारमपाकृतम् सुखिन क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमम् धर्म्यम् सङ्ग्रामम् न करिष्यसि ततः स्वधर्मम् कीर्तिम् हित्वा पापमवाप्यसि अकीर्तिम् चापि भूतानि प्रतयिष्यन्ति तेभ्ययाम् सम्भावितस्य चाकीर्तिः मरणात् तिरिच्यते भयात्रणात् परतम् मन्स्यन्ते त्वाम् महारथाः येषाम् च त्वम् बहुमतो भूत्वा यास्यति लाघवम् अवाच्य वादाश्च बहून् वदिष्यन्ति समाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखत्तरम् नु किम् हतो वा प्राप्स्यति स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैव